लोकभाषा प्रभावात् संस्कृतेपि अस्माभिः व्यक्तिः प्रयुज्यते, किन्तु व्यक्तिशब्दः जनार्थे एव न भवति। लोके यद्यत् अभिव्यक्तमस्ति सर्वस्यापि व्यक्तिः इति प्रयोगः कर्तव्यः भवति। शास्त्रे तथैव जनानाम् इति वक्तव्ये बहुत्र मया दृष्टमस्ति। व्यक्तीनां लोकभाषायां तथा प्रयोगः प्रवर्तते, संस्कृते नास्ति। तो व्यक्तेः उपाधिषु, व्यक्तेरुपाधिषु नाम पदार्थस्य उपाधिषु इत्यर्थः। पदार्थस्य उपाधयः, उपाधयः नाम पदार्थस्य स्वरूपनिष्पादकाः धर्माः भवन्ति। सामान्यतः तथा वक्तुं शक्यते। उपाधिः इदानीं पुरस्तात् उत्पीठिका दृश्यते, आयताकारवत्वं कश्चन उपाधिः भवति। पुनः पीतवर्णवत्वं कश्चन उपाधिः, चतुष्पात्वम् उपाधिः। पुनः काष्ठत्वमप्यस्ति, अत्र काष्ठत्वमप्युपाधिः। उपादयः पदार्थस्वरूपनिष्पादकाः धर्माः भवन्ति। तस्मात् व्यक्तेः उपाधिषु संकेतग्रहणं व्यक्तौ न भवति इति वदति। व्यक्तौ न भवति। तत् ग्रन्थः इत्युक्ते ग्रन्थे न भवति, ग्रन्थत्वे भवति इत्यर्थः। ग्रन्थत्वे भवति। व्यक्तेरुपादिषु संकेतः गृह्यते, न व्यक्तौ। किं कारणम् इति प्रश्नः। व्यक्तौ भवति किं कारणम्? आनन्त्य व्यभिचार दोष आपातात्। अत्र वाक्यविरामः प्रदर्श्यते, वाक्यविरामः न भवति। येषु एव हि व्यक्तेरुपादिषु संकेतो गृह्यते नौ व्यक्तौ आनन्त्य व्यभिचार दोषापातात् इति अखण्डं वाक्यं। विरामः अस्ति वा तत्र? विरामः न भवेत्। केचन हिन्दीपण्डिताः तथा भवन्ति, एवमेव मुद्रणं कुर्वन्ति। सर्वत्र विरामः विरामः विरामः। सर्वे हिन्दीपण्डिताः समीचीनाः न सन्ति। तो सर्वे हिन्दीपण्डिताः ग्रन्थान् कुर्वन्ति। आनन्त्यदोषः भवति। व्यभिचारदोषः न, आनन्त्यदोष एव व्यभिचारः भवति। तावदेव लक्षणे तत्र त्रुटिं जनयति। आनन्त्यदोषः भवति इति उच्यते। कथम् आनन्त्यदोषः? व्यक्तौ केवलं व्यक्तौ संकेतग्रहणम् इति स्वीक्रियते चेत् का क्षतिर्भवति? अत्र गौश्चरति इति मया प्रयोगः क्रियते। अत्र गौश्चरति, गौश्चरति इति प्रयोगे कृते तत्र अन्या कापि गौः चरन्ती अस्ति। इदानीं गौश्चरति इति अत्र मया शब्दप्रयोगः कृतः खलु, गोशब्दः यः, सः केवलम् एतद्व्यक्तिसम्बद्धो जातः, सः शब्दः। अपरा काचित् गौः अस्ति, तत्रापि गौश्चरति इति प्रयोगे कर्तव्ये व्यक्तेः भिन्नत्वात् शब्दोऽपि भिन्नः इत्यङ्गीकरणीयं भवति। व्यक्तिः भिन्नः खलु, तर्हि भिन्नव्यक्तिप्रतिपादकः भिन्नः शब्दः इत्यङ्गीकरणीयः।
व्यक्तौ संकेतग्रहणम् इति स्वीक्रियते चेत् अयं कः पदार्थः इति कश्चन बालः वृद्धं पृच्छति, वृद्धः उक्तवान्, वृद्धानाम् एज्ड् इति न उक्तवान्, अयम् अश्वशब्दवाच्यः। तर्हि अश्वे संकेतग्रहणं न अश्वत्वे संकेतग्रहणम्। यदि अश्वे संकेतग्रहणम् इति उच्यते तदा अपरः अश्वः यदा दृष्टः तदा एषः शब्दः प्रयोक्तुं न शक्यः। किमर्थम्? एतद्व्यक्तिसम्बद्धत्वात्। व्यक्तयस्तु भिन्नाः, व्यक्तयस्तु अनन्ताः सम्भवन्ति जगति। व्यक्तयः यावत्यः सम्भवन्ति तावन्तः वाचकाः शब्दापि आवश्यकाः इति स्थितिः अत्र आपतति। तस्मात् अनन्तगोशब्दाः सन्ति, अनन्त अश्वशब्दाः सन्ति, अनन्तवृक्षशब्दाः सन्ति, अनन्तशिलाशब्दाः सन्ति। एवं डिक्षनरी मध्ये सङ्गृहीतः कः शिलाशब्दः, कः वृक्षशब्दः इति प्रश्नः भवति। तस्मात् व्यक्तौ संकेतग्रहणम् इत्युच्यते चेत् शब्दानाम् आनन्त्यमङ्गीकरणीयं भवति। आनन्त्यं भवति। तो हि सृष्टिः अनन्ता अस्ति, अनन्तसृष्टिः अस्ति। सः दोषः भवति। तर्हि उपाधौ संकेतः स्वीक्रियते चेत् एवम् आपत्तिः न भवति वा? न भवति। उपाधौ स्वीक्रियते चेत् न भवति। किमर्थं न भवति? उपाधिः या अस्ति, उपाधिः व्यापिका भवति। अस्यां गोव्यक्तौ अपि गोत्वमस्ति, तस्यां गोव्यक्तौ अपि गोत्वमस्ति, अपरस्यां गोव्यक्तौ अपि गोत्वमस्ति। गोत्वं व्यापकतया समानम्। तस्मात् तर्हि गौः इति उच्यते चेत् जगति विद्यमानाः सर्वाः गावः उक्ताः स्युः अवश्यम्। गौः इति कश्चन उच्चारयति चेत् जगति विद्यमानाः सर्वाः गावः उक्ताः भवन्ति। तर्हि गौश्चरति इत्युच्यते चेत् का गौः चरति इति प्रश्नः सम्भवति खलु चेत् सर्वेपि शब्दाः प्रकरणादिबलात् विशिष्टमर्थं प्रतिपादयन्ति। मूलतः एकमेव अर्थं प्रतिपादयन्ति, प्रकरणादिवैशिष्ट्येन विशिष्टं कञ्चन अर्थं प्रतिपादयन्ति। प्रकरणादीनां प्रभावः तत्र भवति, विशिष्टे अर्थे स्वीकरणीये। न क्लेशः। प्रकरणादि बलादेव तथा भवति। तो हि अत्र अन्यथा किं भवति? गौश्चरति, गौः गच्छति इत्यादि वाक्यप्रयोगे जगति विद्यमानाः सर्वाः गावः गच्छन्ति इति स्थितिः भवति। यतोहि गोत्वस्य व्यापकत्वात् गोत्वे संकेतः इति कारणात् सर्वाः गावः गच्छन्ति इति आपत्तिः भवति। सा आपत्तिः न भवति, यतोहि विशिष्टः अर्थः प्रकरणादिभिः विशिष्यते। तेन पृथक्त्वम् अस्माभिः स्वीकर्तुं शक्यते। यदि व्यक्तौ एव स्वीक्रियते चेत् विशिष्टः अर्थः स्वीकर्तुं शक्यते, किन्तु आनन्त्यदोषः दुष्परिहरः भवति। आनन्त्यदोषः दुर्निवारः भवति। नैयायिकाः कथयन्ति
जातिविशिष्टव्यक्तौ सङ्केतः। वैयाकरण आलङ्कारिकप्रवृत्तयः उक्तवन्तः व्यक्तौ सङ्केतः न भवति, जातौ सङ्केतः, उपाधिषु सङ्केतः इति उक्तवन्तः। नैयायिकाः कथयन्ति उपाधिविशिष्टव्यक्तौ सङ्केतः। उपाधिविशिष्टव्यक्तौ न स्वीक्रियते अस्माकं गोष्ठ्यां। नैयायिकाः स्वगोष्ठ्यां तथा घोषणं कृतवन्तः। तेषामेव आत्मीयाः, तेषामेव शिष्याः, तेषामेव अतिथयः तत्र घोषणं क्रियते। जातिविशिष्टव्यक्तौ सङ्केतः इति। उपाधिविशिष्टव्यक्तौ सङ्केतः इति यः नियमः अस्ति सः समीचीनः नास्ति। भवन्तः किञ्चित् चिन्तयतु, भवद्भिरेव ज्ञातुं शक्यः। नैयायिकाः सर्वं सम्यक् कथयन्ति इति भवान् मा गृह्णातु। पृथ्वीत्वावच्छिन्न पृथ्वीत्वावच्छेदकतावच्छेदकतावच्छिन्न पृथ्वीत्वं अस्माभिः श्रूयते। त्वं सम्यक् स्यात्, बहु सम्यक् स्यात् इति चिन्त्यते। यतोहि अर्थावगमनं न भवति। बहु सम्यक् अन्यपण्डितानामपि सा एव स्थितिः भवति। अधिकरणतावच्छेदेन अवशिष्टत्वम् अत्र अवस्थितम् इति यतो चेत् न स्यात्, किमपि स्यात् इति चिन्तयति। सम्यक् परिशीलयतु, किमपि नास्ति। जातिविशिष्टव्यक्तौ सङ्केतः इति स्वीक्रियते चेत् कोशे विद्यमानः शब्दः कुत्र सङ्केतं प्राप्नोति? दर्शयतु, वक्तुं शक्यते वा? कोशे विद्यमानस्य शब्दस्य जनरलैजेशन् आवश्यकमस्ति। प्रकरणादि अन्यकारणैः तस्य विशिष्टार्थप्रतिपादकत्वम् आपादनीयमस्ति, आरोपणीयमस्ति बलात्। प्रकरणे शब्दकोशे विद्यमानः गोशब्दः किं जाति विशिष्ट गो व्यक्तिं प्रतिपादयति? वदतु तार्किक परब्रह्मन् कुत्र अस्ति? नैयायिकैः उक्तं सम्यक् सर्वमस्ति इति मा चिन्तयतु। कस्मिन् गुरुकुले त्वया अधीतं? मया विश्वनाथपञ्चानन गुरुकुले। तदेव न्यायदृष्ट्या भवान् चिन्तितवान् इति कारणादेव मया पृष्टः। विश्वनाथपञ्चाननाः न्यायशास्त्रज्ञेषु कतिपयेषु वरिष्ठेषु अन्यतमः। तस्य गुरुकुले अध्ययनं त्वया कृतम्, अत एव तथैव दृष्टिः चलति। कर्कशबुद्धिः। अनन्त्यदोषः भवति। पुनः तत्र सङ्केतः यः भवद्भिः उच्यते कोशादिषु वर्तमानस्य अथवा ग्रन्थे विद्यमानस्य, न्यायग्रन्थे गौश्चरति इति वाक्यमस्ति। का गौः? अस्माकं तथा नास्ति। अस्माकं गोशब्दः विशिष्टमर्थं प्रतिपादयति। कथं प्रतिपादयति? प्रकरणादीनां साहाय्यं स्वीकृत्य विशिष्टमर्थं प्रतिपादयति। नैयायिकानां त्रुटिः ज्ञायते खलु, बहु स्पष्टमस्ति। एवं संकेतः अस्मात् शब्दादयमर्थो बोद्धव्यः इत्याकारिका ईश्वरेच्छा संकेतः
संकेतमनुसृत्य शब्दः अर्थं प्रतिपादयति। तत्र अर्थं प्रतिपादयति नाम ज्ञापयति, प्रतिपद्यते नाम जानाति, प्रतिपादयति नाम ज्ञापयति। तत्र प्रतिपादनं ज्ञापनं व्यापारः भवति, क्रिया भवति। तर्हि संकेतनिमित्तक अर्थप्रतिपादनव्यापारः अभिधा इति उच्यते। शब्दस्य संकेतनिमित्तकः अर्थप्रतिपादनव्यापारः अभिधावृत्तिः। संकेतग्रहणं नास्ति चेत् वाच्यार्थज्ञानं न भवति। पुनः लक्ष्यार्थस्य व्यङ्ग्यार्थस्य च उन्मीलने विकासे वाच्यार्थः आवश्यकः। वाच्यार्थरूपभूमिकां विना लक्ष्यार्थः अपि न सम्भवति, व्यङ्ग्यार्थः अपि न सम्भवति। स्वाभाविकः अर्थः प्रथमः आवश्यकः, सः मुख्यः तस्य शब्दस्य। तत् वाच्यार्थज्ञानं प्रथमम् आवश्यकं। तत्तु कोशादिभिः गृहीतुं शक्यमस्ति। ऊर्ध्वव्यवहारतः, कोशतः, आप्तोपदेशतः शब्दस्य संकेतग्रहणं सम्पादनम्। अन्यथा किमुक्तम् इति न ज्ञायते। संकेतग्रहणं किञ्चित् आवश्यकम्। एवम् अभिधा वृत्तान्तः अत्र संक्षेपेण समाप्तः अस्ति। इतः परं द्वितीया शक्तिः वाच्यार्थोऽभिधया बोध्यो लक्ष्यो लक्षणया मतः इति कारिकायां पूर्वम् उक्तवान्। अथ लक्षणा इति आरभते। इतः परं लक्षणा भवति। लक्षगति अङ्कनयोः इति धातुः अस्ति। लक्षयति इति रूपं भवति। तस्य युच् प्रत्ययः क्रियते चेत् लक्षणा इति शब्दः निष्पद्यते। लक्षयति नाम अंकयति, सूचयति। अभिधत्ते नाम वदति, साक्षात् वदति, तत् सूचयति। लक्षयति, सूचयति। उपलक्ष्यते इत्यादिकं च एतेन तदपि उपलक्ष्यते। सामान्यतः लोकेपि प्रयोगः अस्ति। लक्षणा नाम द्वितीया शक्तिः शब्दस्य। लक्षणायाः विषये केचन उक्तवन्तः अभिधा पुच्छभूता लक्षणा। अभिधायाः एव पुच्छरूपेण तिष्ठति। सत्यम्, अभिधा पुच्छरूपेण तिष्ठति। अभिधा स्वकार्यं करोति। स्वकार्यं करोति नाम किं भवति? वाच्यार्थं प्रतिपादयति। वाच्यार्थप्रतिपादनम् अभिधायाः कार्यं। वाच्यार्थं प्रतिपादयति एव। कोऽपि आर्डर् करोतु, मा करोतु, अथवा स्टे स्वीकरोतु कोर्टतः, अथवा प्रतिपादयति। तदा अभिधया प्रतिपादितः अर्थः यदि तत्र वक्तुः प्रतिपाद्य अर्थदृष्ट्या न संगच्छते, वक्तुः प्रतिपाद्यः कश्चन अर्थः अस्ति खलु, तद्दृष्ट्या यदि न संगच्छते तर्हि सः अर्थः तिरस्कृतो भवति। वाच्यार्थः पार्श्वे उपस्थाप्यते। सर्वत्र अस्माकं मुख्यः अर्थः एव वाक्यार्थे वर्तते इति तु नास्ति। वाच्यार्थ एव वाक्यार्थरूपेण अस्माभिः पर्यन्ते स्वीक्रियते इति नास्ति भाषायां। तथा अस्ति चेत् अस्माकं भाषा अत्यन्तं सङ्कुचिता भवति। भाषायाः सत्वं, सौन्दर्यं सर्वम् अपगतं भवति। भाषायाः सौन्दर्यं वाच्यार्थे नास्ति। ये वाच्यार्थमात्रबुद्धयः सन्ति ते अत्यन्तं सङ्कुचिता भवन्ति। तेषां मनः नूतनं कल्पयितुं न शक्नोति।
वाच्यार्थमात्रसम्बद्धः। केचन तथा दृश्यन्ते। किञ्चित् वक्रवाक्यं वयं कुर्मश्चेत् अवगमनमेव न भवति। किञ्चित् व्यङ्ग्यार्थयुक्तं किञ्चित् लक्ष्यार्थयुक्तं वाक्यं कथयामश्चेत् अवगमनं न भवति। किं किं किम् इति पृच्छति। न सन्ति वा तथा? बहवः सन्ति। ते वाच्यार्थमात्रनिष्ठबुद्धयः भवन्ति। वाच्यार्थमात्रनिष्ठा भाषायाः संकोचं जनयति, सत्वम् अपगमयति, सौन्दर्यं नाशयति। यदि सौन्दर्यम् अपेक्षितं तर्हि वाच्यार्थं भूमीकृत्य अपरः स्तरः अस्माभिः आरोढव्यः भवति। तदा वाच्यार्थस्य तिरस्कारः कर्तव्यः भवति। तस्मात् लक्षणाप्रयोगः केवलं शास्त्रेण सर्वत्र जनजीवने, सर्वत्र व्यवहारे, सर्वत्र लक्षणा अस्ति। केवलं शास्त्रे इति न मन्तव्यम्। शास्त्रे लक्षणायाः स्वरूपादिकम् एवं विविच्य निरूप्यते। व्यवहारे निरूपणं नास्ति। इदानीं सर्वेषु शास्त्रेषु प्राय लक्षणा अङ्गीकृता। नैयायिकापि अङ्गीकुर्वन्ति, मीमांसकाः अङ्गीकुर्वन्ति। ताभ्याम् अङ्गीकृता चेत् किञ्चित् परिष्कृता वृत्तिः इत्यर्थः। यतोहि सर्वं परिष्कृत्य चिन्तयन्ति। मीमांसकाः नैयायिकाः सर्वं परिष्कर्तुम् इच्छन्ति। शक्यसम्बन्धो लक्षण इत्यादि लक्षणायाः लक्षणं ते कथयन्ति। अस्माकं लक्षणायाः लक्षणमत्र किञ्चित् भिन्नतया विवृतमस्ति। वाच्यार्थस्य च लक्ष्यार्थस्य च यः सम्बन्धः भवति, सादृश्यसम्बन्धः, अग्निर्माणवकः इत्यादिषु अग्नेः माणवकस्य च मध्ये सादृश्यसम्बन्धः, कदाचित् जन्यजनकभावसम्बन्धः अर्थात् कार्यकारणभावसम्बन्धः, आश्रयभावसम्बन्धः, तादर्थ्यसम्बन्धः, एवं बहवः सम्बन्धाः ये सन्ति। तैः सम्बन्धैः वाच्यार्थात् पृथग्भूतः अर्थः लक्षितो भवति इति तैः उच्यते। स्यात् गङ्गायां घोषः इत्यत्र गङ्गातीरे घोषः इत्यर्थः। गङ्गायाः गङ्गातीरस्य च मध्ये सामीप्यसम्बन्धः अस्ति। सः सम्बन्धः तत् घोषं तीरे अवस्थापयति इति कथयति। स्यात् मुखं चन्द्रः इति प्रयुज्यते। अग्निर्माणवकः इत्यादिषु वो माणवकः अग्निः समानः इति अर्थः सादृश्यसम्बन्धात् भवति। द्वयोः सादृश्यसम्बन्धः अस्ति इति कारणात् माणवकः अग्निः। सादृश्यसम्बन्धः अयं बालकः अग्निसमानः इत्याकारकमर्थं सूचयति। इति सम्बन्धः तत्र अन्यस्य अर्थस्य प्रतिपादकः इति नैयायिकाः कथयन्ति। शक्यसम्बन्धो लक्षणः। तर्हि लक्षणा कुत्र अस्ति? नैयायिका तूष्णीं स्थिता। नैयायिकयुक्तं सम्यक् नास्ति। अत्र अस्माभिः द्वे वृत्ति अङ्गीक्रियेते इति पूर्वं प्रतिज्ञातवन्तः। भवद्भिः उच्यतां वृत्तिसामान्यलक्षणं किम्? वृत्तिसामान्यलक्षणं वक्तुं न शक्यते। किमर्थम्? अभिधा
अस्ति सा शक्तिः इत्युच्यते। अभिधा शब्दे अस्ति। इदानीं लक्षणसम्बन्धे शब्देन अस्ति, किन्तु शब्दवृत्तिः इति तैः उच्यते। कथं शब्दवृत्तिः? तेषां मते शब्दस्य अर्थप्रतिपादकत्वं वृत्तिः इति वक्तुं न शक्यं। सामान्यलक्षणं किञ्चित् वक्तव्यं खलु। कपिलायाः गोः किं लक्षणं, श्वेतायाः गोः किं लक्षणं, कृष्णायाः गोः लक्षणं किम् इति प्रश्नाः सन्ति खलु। तत्र अस्माभिः श्वेतायाः कृष्णायाः इति कथनापेक्षया सा स्नाद्यमान् पिण्डो गौः इति गोसामान्यलक्षणम् उच्यते। तत् उक्त्वा एवं कृष्णवर्णः अपि अत्र विन्यस्तः अस्ति इति कारणेन कृष्णा गौः इति ततः परं विशिष्य उच्यते। सामान्यलक्षणम् आवश्यकं। सामान्यलक्षणं नास्ति चेत् सा गौः इति वक्तुमेव न शक्यते। ते वृक्षाः इति उच्यन्ते, पनसवृक्षः अपि अस्ति। अयं पनसत्वविशिष्टः वृक्षः, वृक्षत्वं तु अस्ति। न्यायशास्त्रे उच्यते विशिष्टं शुद्धात् नातिरिच्यते इति। एवमेव अत्र वृत्तिसामान्यलक्षणं किम् अस्ति सार्? अरे अर्थप्रतिपादकत्वम्। अर्थप्रतिपादकत्वं वृत्तिसामान्यलक्षणं वा? तर्हि मया उच्यते एवं हस्तेन अथवा एवं क्रियते चिह्नेन आगच्छति, तर्हि एतत् चिह्नः अपि वृत्तिः स्यात् तव मते। न न न तथा नाङ्गीक्रियते। शब्दस्य अर्थप्रतिपादकत्वं वृत्तिः इत्युच्यते। तर्हि भवतां लक्षणा शब्देन अस्ति। सम्बन्धे अस्ति। वृत्तिसामान्यलक्षणमेव भवद्भिः प्रतिपादयितुं न शक्यम्। सर्वशास्त्रोपकारकम् इति करटध्वनिं गोष्ठ्यां जनयन्ति। सर्वशास्त्रोपकारकं न्यायशास्त्रं। वृत्तिसामान्यलक्षणमेव भवद्भिः प्रतिपादयितुं न शक्यं। कुतः? सर्वशास्त्रोपकारकत्वम्। सर्वशास्त्रोपकारकत्वम् एकेन अंशेनापि न्यायशास्त्रे न सिद्ध्यति। अग्रे कदाचित् सेत्स्यति वा? अस्मिन् ब्रह्माण्डे अस्मिन् कल्पे न भवति। सर्वशास्त्रोपकारकत्वं केन अंशेन वदतु? एकम् अंशं प्रदर्शयतु। ओके, तद्दृष्ट्या एकेन अंशेन इति स्वीकुर्मः। भवत्सु केचन न्यायप्रियाः सन्ति वा? न्यायशास्त्रप्रियाः भवन्तः प्रयत्नं कर्तुमर्हति। केन अंशेन न्यायशास्त्रं सर्वोपकारकम् इति उच्यते। न काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति वाक्यमस्ति। पाणिनीयं सर्वशास्त्रोपकारकं न संशयः। तो सर्वस्मिन् शास्त्रे यदा वाक्यवस्माभिः उच्यते समासः भवति, सन्धिः भवति, तेनैव गम्यते खलु। समासो वा सन्धिर्वा साहित्यशास्त्रात् अन्यस्मात् अन्यत्वात् शास्त्रात् न प्रतिपाद्यते। केवलात् व्याकरणशास्त्रात् केवल व्याकरणशास्त्रशरणतया एव समासादिज्ञानं। तत्पुरुषसमासः अत्र अस्ति इति ज्ञायते। तत्पुरुषसमासः अत्र अस्ति त्वया कथं ज्ञातं? मीमांसाशास्त्राध्ययनेन नास्ति। भवान् मिथ्या वदति, मिथ्यावक्ता इति उद्घोषयितुम् अत्र खेदः अनुभूयते। भवान् मिथ्या वदति। न्यायशास्त्र न व्याकरणशास्त्रात् त्वया अधीतं, तत्पुरुषसमासः अत्र अस्ति इति यद् ज्ञानं सर्वत्र आवश्यकं खलु। सर्वशास्त्रोपकारकं तत्।
एवं न्यायशास्त्रस्य दर्शयति। न्यायशास्त्रस्य एकमपि दर्शयितुं न शक्यते। तत्र केचन उक्तवन्तः न्यायशैल्या अन्यशास्त्रग्रन्थाः विरचिताः सन्ति खलु, न्यायशैली। तस्मात् न्यायशास्त्राध्ययनं विना अन्यशास्त्रग्रन्थाध्ययनं परिपूर्णतां न गच्छति। तस्मात् सर्वशास्त्रोपकारकत्वं। न्यायशास्त्राध्ययनेन किं भवति? शैलीज्ञानं। शैलीज्ञानेन अन्यान्यशास्त्रग्रन्थप्रवेशः सुष्ठु भवति इति केचन नैयायिकाः उक्त्वा चायपानार्थं निर्गता। यदि प्रश्नः पात्यते तर्हि पतिता भवति। तेपि जानन्ति अन्तः, अरे शैली न शास्त्रं। शास्त्रं वा शैली? शैली न शास्त्रं। भवतां मते शैली शास्त्रं वा शैली? स्टैल्। शैली न शास्त्रं। शास्त्रप्रमेयः न भवति। भवतां खेदः भवति चेत् किमपि कर्तुं न शक्यं। किञ्चित् खिन्न एव दृश्यते। अलङ्कारिकाणां गोष्ठ्यां नैयायिकाः खण्ड्यन्ते। यतोहि अलङ्कारिकान् अत्यन्तं द्विषन्ति। व्यञ्जनां प्रतिपादितवन्तः खलु, व्यञ्जनाखण्डनार्थं प्रयासं कृतवन्तः। किन्तु रावणवत् जातः। रावणः किं कृतवान्? कैलासपर्वतम् उत्पाटयितुम् उद्युक्तः। ज्ञायते वा कथा? कैलासपर्वतम् उत्पाटयितुम् उद्युक्तः, अन्तः एवं हस्तं स्थापितवान्, तदेव लग्नं जातम्। कैलासपर्वतः एवं स्थितः, तदा हा इति आक्रोशं कृतवान्, रोदनं कृतवान्। हस्तः कैलासपर्वतस्य अन्तः एव लग्नो जातः। तावत् वेट् आसीत्। बहु साहसं, बुद्धिहीनं कार्यं। कैलासपर्वतस्य उत्पाटनं शक्यते रावणेन। तत्कार्यार्थं प्रवृत्तिः वस्तुतः न कर्तव्या आसीत्, कृतवान्, किन्तु हस्तः पीडितो जातः। जयन्तभट्टादीनां सा एव दशा जाता। जयन्तभट्टादयः केचन काशीपण्डिताः सन्ति। ते व्यञ्जनापरमद्वेषिणः सन्ति। नैयायिकमते तर्हि लक्षणालक्षणम् उक्तं, शक्यसम्बन्धो लक्षणा इति। अत्रैव भवतां पातः अस्ति। वृत्तिसामान्यलक्षणं किम्? अर्थप्रतिपादकत्वं। तर्हि चिह्नादिकमपि अर्थप्रतिपादनं करोति इति कारणात्, तत्रापि अर्थप्रतिपादकत्वम् अस्ति इति कारणात् चिह्नादिकमपि वृत्तिः स्यात् इति आपत्तिः भवतां मते। प्रतिपादनं नाम किं? ज्ञापनम्। अस्माकं तथा न उच्यते। शब्दनिष्ठः अर्थप्रतिपादनव्यापारः वृत्तिः, सा त्रिधा, अभिधा, लक्षणा, व्यञ्जना। कथं व्यवस्था अस्ति? भवतां साफ्ट्वेर् एव सम्यक् अस्ति। एकं टैप् क्रियते, वि आर् गोयिङ्ग् इति उच्यते, वि वास् गोयिङ्ग् एवं किमपि उच्यते। साफ्ट्वेर् सेटिङ्ग् सम्यक् न जातं। किं वृत्तिसामान्यलक्षणं? नैयायिकाः लक्षणायाः परमलक्षणत्वेन शक्यसम्बन्धो लक्षणा इति अङ्गीकुर्वन्ति। तेषामेव प्रियं तत्। पुनः न्यायशास्त्रस्य सर्वशास्त्रोपकारकत्वं साहित्यशास्त्रे तु नाङ्गीक्रियते। अन्ये शास्त्रज्ञाः किमपि वा कुर्वन्ति, पक्षपातबुद्ध्या किमपि वा कुर्वन्ति। यतोहि न्यायप्रतिपादिताः, न्यायशास्त्रे प्रतिपादिताः सर्वे एव प्रमेयाः अपरस्मिन् शास्त्रे खण्डिताः। तर्हि किं शास्त्रोपकारकत्वं भवतां स्थितं? किं शौर्यं भवतां? सर्वे वाक्यार्थाः खण्डिताः।
न्यायशास्त्रमात्रात् लभ्यते अयमंशः इमम् अंशं स्वीकृत्य अन्ये शास्त्रज्ञाः स्वस्वशास्त्रे स्वशास्त्रं प्रवर्तयन्ति चालयन्ति इति काचित् स्थितिः अस्ति चेत् दर्शयेत्। सर्वशास्त्रोपकारकत्वं स्वीकुर्मः। नैयायिकाः स्वप्रतिष्ठां प्राप्तुं किं कृतवन्तः? काणादं पाणिनीयं च सर्वशास्त्रोपकारकं कश्चन पण्डितः उक्तः कदाचित्। केचन कुतूहलेन पृष्टवन्तः इदं वाक्यं कुत्र अस्ति? तत् बहुकालात् श्रूयते। बहुकालात् श्रूयते इति उक्तः। तेन किं भवति? कश्चन वृद्धः उक्तवान् स्यात्, न ज्ञायते, कलहः न भवति। कुतः? तेनैव सृष्टं तत् प्रथमतया। ते कुत्रापि नास्ति। पुनः तद् वास्तविकं चेत् भवतु इति स्वीक्रियते। यदि वास्तविकं तर्हि सम्प्रदाये कोऽपि प्राक्तनः प्रशंसाबुद्ध्या उक्तवान्, तत् गुरुशिष्यपरम्परायां कर्णाकर्णिकया एवम् आगच्छति इति वक्तुं शक्यते। वास्तविकमपि नास्ति, पुनः स्वप्रतिष्ठार्थम् उच्यते। पुनः यः कणादः अस्ति सः नैयायिकान् बहु तर्जयति। नवीनन्यायशास्त्रज्ञाः किं कृतवन्तः? प्राचीनन्यायशास्त्रं वैशेषिकदर्शनं च स्वीकृत्य मिक्स् कृत्वा नवीनन्यायदर्शनम् इति कृतवन्तः। तत्र गौतमः पुनः कणादः एतौ द्वौ भिन्नौ खलु। तौ द्वौ मम अन्याय्यं जातम् इति नवीनन्यायज्ञान् प्रतिक्षणं शपन्ति। मया तथा न इष्टम्। तस्मात् शक्यसम्बन्धो लक्षणा इति न्यायलक्षणं स्वीकर्तुं न शक्यते। वृत्तिसामान्यलक्षणस्य वक्तुम् अशक्यत्वात्। वृत्तिसामान्यलक्षणमेव न मास्तु, विशिष्टं भवद्भिरेव उक्तं, विशिष्टं शुद्धात् नातिरिच्यते। विशिष्टं शुद्धात् नातिरिच्यते। भवतां पुनः पुनः सा युक्तिः आगच्छति। दिनकरीग्रन्थं भवन्तः पठन्तु, एषा युक्तिः भवति। मुक्तावलीग्रन्थं भवन्तः पठन्तु, एषा युक्तिर्भवति। विशिष्टं शुद्धात् नातिरिच्यते। तर्हि आलङ्कारिकाणां मते लक्षणाय किं लक्षणम् इति चेत् कथयति। मुख्यार्थबाधे तद्युक्तः ययान्योऽर्थः प्रतीयते रूढे प्रयोजनाद्वासौ लक्षणा शक्तिरर्पिता। सम्यक् उक्तम्। लक्षणा नाम अर्पिता शक्ति। एतत् गतवर्षे आसीत् वा? एषा एव कारिका आसीत् खलु। मुख्यार्थबाधे तद्युक्तः। मुख्यस्य अर्थस्य बाधः भवेत्, मुख्यार्थबाधः भवेत्। तस्मिन् सति तद्युक्तः मुख्यार्थेन साकं येन केनचित् सम्बन्धेन सम्बद्धः, कार्यकारणादिभावसम्बन्धेन, कार्यकारणभावादिसम्बन्धेन सम्बद्धः। अर्थात् मुख्यार्थस्य अन्यस्य अर्थस्य च कश्चन सम्बन्धः भवेत् इति अभिप्रायः। तद्युक्तः, तद्युक्तः इत्यनेन योगः सम्बन्धः प्रतिष्ठते। यया वृत्त्या अन्यः अर्थः प्रतीयते, अन्यः अर्थः बोध्यते। किमर्थं तद्? रूढेः अथवा प्रयोजनवशात्, रूढिकारणात् अथवा
प्रयोजनवशात् यत्किञ्चित् प्रयोजनं यत्किञ्चित् फलम् अस्ति इति कारणात् अपरः अर्थः प्रतीयते, यया प्रतीयते सा लक्षणा। सामान्यतः तथा दृश्यते। शब्दप्रयोगे सति शब्दस्य मुख्यः अर्थः बाधितो भवेत्, सः मुख्यः अर्थः बाधितो भवति। किं कारणं? रूढिः अथवा प्रयोजनं कारणं। रूढिवशात् वा प्रयोजनकारणात् वा मुख्यस्य अर्थः बाधः सम्भवति। मुख्यस्य अर्थस्य बाधः नाम मुख्यः अर्थः तत्र श्रोतुः प्रतिपादयितुं वक्तुः प्रतिपादयितुम् इष्टम् अर्थं न प्रतिपादयति, तस्मात् सः बाध्यते। प्रतिपादितस्तु भवति वाच्यार्थः, शब्दे उच्यते इति वाच्यार्थस्तु प्रतिपाद्यते एव, किन्तु सः अर्थः तत्र वक्तुः इष्टः न भवति। रूढिकारणात् अथवा प्रयोजनकारणात् मुख्यस्य अर्थस्य बाधः भवति। ततः परं केनचित् सम्बन्धेन सम्बद्धः अन्यः अर्थः कयाचित् वृत्त्या द्योत्यते, काचित् वृत्तिः प्रतिपादयति। मुख्यस्य अर्थस्य बाधः यदा भवति तदा वाक्यार्थः एव न भवति, तदा काचित् वृत्तिः किं करोति? कञ्चन सम्बन्धमाश्रित्य अपरमर्थं प्रतिपादयति, येन अर्थेन वाक्यार्थः सिद्धः भवेत्। तमेव अर्थं सम्बद्धं यं कञ्चन अर्थं न, वाक्यार्थसाधकमर्थमेव अपरमर्थं प्रतिपादयति। सा वृत्तिः लक्षणा इत्यर्थः। अपरमर्थं प्रतिपादयति। अभिधा किमर्थं न प्रतिपादयति? केचन उक्तवन्तः अभिधा एव तमपि अर्थं प्रतिपादयति। तद् भवतां पञ्चमपरिच्छेदे भवति। अभिधा एव गङ्गायां घोषः इत्यत्र गङ्गाप्रवाहे घोषः इत्याकारकम् अर्थं प्रतिपादितवती। गङ्गायां घोषः इत्युक्ते सति गङ्गाप्रवाहे कश्चन अभीरग्रामः स्थातुं न शक्नोति, तस्मात् वाक्यार्थपूरणं न शक्यम्, अन्यमर्थं ददातु। अभिधा एव अन्यमर्थं ददाति, यथा आपणिकः फेनकं ददातु इति एकं फेनकं एतत् मास्तु, अपरं फेनकं अपरं फेनकम् अपरः ददाति, किमर्थम्? सत्यं खलु? भवन्तः पक्षपातबुद्ध्या चिन्तयन्तु, तस्मात् सम्यक् उक्तवान् ग्रन्थकारः, ग्रन्थकारोपरि विश्वासः नास्ति। अभिधा एव प्रतिपादयति, किमर्थं लक्षणम्? अत्र कश्चन आपणिकः अस्ति, सः नैव पश्यति, फेनकं न ददाति। आपणिकस्य दृष्ट्या अस्माकम् आवश्यकता अस्ति, तस्य कापि आवश्यकता एव नास्ति जीवने। आपणं गच्छामः चेत् सः न पश्यति, तस्य आवश्यकता एव नास्ति। अस्माकम् आवश्यकता अस्ति, आवश्यकता अस्माकमिति कारणात् अस्माभिः पुनः पुनः प्रष्टव्यम्। कीदृशः जनः? अत्र तु तथा न। आपणिकः सम्यक् अस्ति, एतत् फेनकमेकं प्रदत्तवान्, मास्तु इत्युक्ते अपरं दत्तं, तदपि मास्तु इत्येतत् अन्यदपि ददाति। तस्मात् द्वितीया वृत्तिः नापेक्षिता इत्यपि केचन उक्तवन्तः। द्वितीया वृत्तिः नापेक्षिता, अपेक्षिता वा? द्वितीया वृत्तिः कुतः? अभिधा एव वदति। तेन चिन्तनं सम्यक् कृतम् इति भाति।
मीमांसकाः कथयन्ति शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः। शब्दः बुद्धिः कर्म। शब्दः रामादिः घटादिः इति न्यायशास्त्रे। रामादिः बुद्धिः अस्माकं बुद्धिः। कर्म नाम यागादिकर्म, देवपूजा स्तोत्रं भजनं यत्किञ्चित् भवति। मीमांसा शास्त्रदृष्ट्या यागादि कर्म भवति। एतानि शब्द बुद्धि कर्माणि एकवारम् एकं कार्यं कृत्वा विरामं प्राप्नुवन्ति, विरतानि भवन्ति। यथा रामो वनं गच्छति इति वाक्ये रामः दाशरथे वनं काननं गच्छति व्रजति इति एकवारमेव त्रयः अर्थाः शब्दाः स्वं स्वम् अर्थं प्रतिपादयन्ति अभिधया। अभिधा किं करोति? एकवारम् अर्थं प्रतिपादयति। सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इत्यपि कथयन्ति। अभिधा किं करोति? एकवारं वाच्यार्थं प्रतिपादयति, द्वितीयवारं न प्रतिपादयति। द्वितीयवारं प्रतिपादनम् अपेक्षितं चेत् पुनः उच्चारः कर्तव्यः। एकवारम् उच्चारः क्रियते चेत् एकवारमेव अर्थं प्रतिपादयति। विरम्य व्यापारः नास्ति, विरम्य व्यापाराभावः। स्वमर्थं प्रतिपादयति तदा सा वृत्तिः विरता भवति। यज्ञः अपि तथैव। यज्ञः भवतः स्वर्गः आवश्यको वा? स्वर्गः। तर्हि भवान् ज्योतिष्टोमयागं करोति। ज्योतिष्टोमयागेन स्वर्गप्राप्तिर्भवति मरणानन्तरं। मरणात् पूर्वं न भवति, अथवा मरणं मा भवतु स्वर्गप्राप्तिरस्तु इत्यपि न प्रार्थनीयम्। स्वर्गः भवतः कृते लब्धः इति चिन्तयतु, स्वर्गः लब्धये। तर्हि ज्योतिष्टोमयागस्य कश्चन अवधिः अस्ति, कालावधिः, कालसीमा अस्ति। तत्कालपर्यन्तं स्वर्गे फलं जनयति, स्वर्गवासरूपफलं जनयति। अनुभवेन तत्फलं क्षीयते। यथा टार्च लैट् क्रियते तदा बैटरी क्षीणं भवति। अनुभवेन यदा फलं क्षीयते तदा व्यालिडिटी श्वः नष्टं भवति इति चेत् अद्य भवान् ज्योतिष्टोमयागा पुनः स्वर्गफलं जनयतु इति वक्तुं न पारयति, पुनः न जनयति। एकवारं फलं जनितवान् ज्योतिष्टोमयागः, पुनः न जनयति। पुनः स्वर्गफलम् आवश्यकं चेत् पुनः यागः कर्तव्यः। अभिधादिवृत्तयापि तथैव। एकवारम् अर्थं प्रतिपाद्य विरता पुनः अर्थं न प्रतिपादयति। पुनः प्रतिपादनं यदि आवश्यकं तर्हि पुनरुच्चारः कर्तव्यः शब्दस्य। तर्हि गंगायां घोषः इत्यत्र गंगाप्रवाहे घोषः इत्याकारकः अर्थः अभिधया प्रतिपादितः। सः वाक्यार्थे अस्माकम् अनिष्टः अस्ति, तर्हि अपरः अर्थः इष्टः, तर्हि पुनः अस्माभिः उच्चारः न क्रियते। उच्चारं विना एव अर्थान्तरं प्रतिपद्यते। तर्हि अभिधां विना अपरावृत्तिः कार्यं करोति इत्यर्थः। मीमांसकाः कथम् उक्तवन्तः? वाक्यशास्त्रज्ञाः अपरावृत्तिः कार्यं करोति।
अधुना